श्रीमद् वाल्मीकि रामायणं सुन्दरकाण्डं सर्गं 7 मोक्षाब्धिरागं सवेश्मजालं बलवान् ददर्श व्यासक्तवैडूर्यसुवर्णजालं यथा महत्प्रावृषि मेघजालं विद्युत्पिनद्धं सविहङ्गजालं निवेशनानां विविधाश्च शालाः प्रधानशङ्गायुध चापशालाः मनोहराश्चापि पुनर्विशाला ददर्श वेश्मात्रिषु चन्द्रशालाः गृहाणि नाना वसुराजितानि देवासुरैश्चापि सुपूजितानि सर्वैश्च दोषैः परिवर्जितानि कपिर्ददर्शस्व बलार्जितानि तानि प्रयत्नाभिः समाहितानि मयेन साक्षादिव निर्मितानि महीतले सर्व गुणोत्तराणि ददर्श लङ्काधिपतिर्गृहाणि ततो ददर्शो श्रुतमेघरूपं मनोहरं काञ्चनचारुरूपं रक्षोधिपस्यात्म बलानुरूपं गृहोत्तमं ह्यप्रतिरूपरूपं महीतले स्वर्गमिव प्रकीर्णं श्रियाज्वलन्तं बहुरत्नकीर्णं नानातरूणां कुसुमावकीर्णं गिरेरिवाग्रं रजसावकीर्णं नारीप्रवेकैरिव दीप्यमानं दडिद्भिरम्बोदवदर्च्यमानं हंसप्रवेकैरिव वाह्यमानं श्रियायुधं के सुकृतां विमानं यथा नगाग्रं बहुधादुचित्रं यथा नभश्च गृहचन्द्रचित्रं ददर्शयुक्ती कृतमेघचित्रं विमानरत्नं बहुरत्नचित्रं महीकृता पर्वतराजिपूर्णा शैलाकृता वृक्षवितानपूर्णाः वृक्षाः कृताः पुष्पवितानपूर्णाः पुष्पं कृतं केसरपत्रपूर्णं कृतानि वेश्मानि च पाण्डुराणि तदा सुपुष्पाण्यपि पुष्कराणि पुनश्च पद्मानि सकेसराणि धन्यानि चित्राणि तथा वनानि पुष्पाह्वयं नाम विराजमानं रत्नं प्रभाभिश्च विवर्धमानं वेश्मोत्तमानाम् अभिचोच्यमानं महाकविस्तत्र महाविमानम् कृताश्च वैडूर्यमया विहङ्गाः रूप्यप्रवालैश्च तदा विहङ्गाः चित्राश्च नाना वसुभिर्भुजङ्गाः जात्यानुरूपास् शुभाङ्गाः प्रवालजाम्बूनदपुष्पपक्षाः सलीलमावर्जितजिह्मपक्षाः कामस्य साक्षादिव बान्धिपक्षाः कृता विहङ्गास् सुमुखाः सुपक्षाः नियुज्यमानास्तु गजाः सुहस्ताः सकेसराश्चोत्पल पत्रहस्ताः बभूव देवी च कृता सुहस्ताः लक्ष्मीस्तथा पद्मिनी पद्महस्ता इतीव तद्गृहम् अभिगम्य शोभनं सविस्मयो नगम् इव चारुशोभनं पुनश्च तत्परमसुगन्धि सुन्दरं हिमात्यये नगमिव चारुगन्धरम् ततः सतां कविरभिवत्य पूजितां चरन्पुरीं दशमुखबाहुपालिताम् अदृश्यतां जनकसुधां सुपूजितां सुदुःखितः पदि गुणवेगनिर्जिताम् ततस्तथा बहुविध भावितात्मनः
कृतात्मनो जनकसुतां सुवर्त्मनः अपश्यतो भवतति दुःखितं मनः सुचक्षुषः प्रविचरतो महात्मनः इति श्रीमद् रामायणे सुन्दरकाण्डे सप्तमः सर्गः। अष्टमः सर्गः। मोक्षाब्धिरागम्। सतस्य मध्ये भवनस्य संस्थितं महद्विमानं मणिवज्रचित्रितं प्रतप्तजाम्बूनद जालकृत्रिमं ददर्श वीरः पवनात्मजः कविः ततः प्रमेया प्रदिकारकृत्रिमं कृतं स्वयं सात्विधि विश्वकर्मणा दिवं गदं वायु पदप्रतिष्ठितं व्यराजदादित्य पदस्य लक्ष्मीवत् न तत्र किञ्चिन्न कृतं प्रयत्नतो न तत्र किञ्चिन्न महार्हरत्नवत् न ते विशेषा नियताः सुरेष्वपि न तत्र किञ्चिन्न महाविशेषवत् तपःसमादान पराक्रमार्जितं मनःसमादान विचारचारिणम् अनेकसंस्थान विशेषनिर्मितं ततस्ततस्तुल्य विशेषदर्शनम् मनःसमादायतु शीघ्रकामिनं दुरावरं मारुततुल्यगामिनम् महात्मनां पुण्य कृतां महार्दिनां यशस्विनामर्घ्यम् उदामिवालयम् विशेषमालम्ब्य विशेषसंस्थितं विचित्रकूटं बहुकूटमण्डितं मनोभिरामं शरदिन्दुनिर्मलं विचित्रकूटं शिखरं किरेर्यता वहन्त्यं कुण्डल शोभिदानना महाशना व्योम चरा निशाचराः विवृत्तविध्वस्त विशाललोचना महाजवाबूदगणाः सहस्रशः वसन्तपुष्पोत्कर चारुदर्शनं वसन्तमासादपि कान्तदर्शनं सपुष्पकं तत्र विमानमुत्तमं ददर्श तत्त्वानर वीरसत्तमः इति श्रीमद् रामायणे सुन्दरकाण्डे अष्टमः सर्गः।